आत्मनो मुखदोषेण बध्यन्ते शुकसारिकाः। बकास्तत्र न बध्यन्ते मौनं सर्वार्थ साधनम्। सर्वार्थ साधनं मौनमाहात्म्यम् अवगम्य अपि संस्कृतार्थं सदा मुखदोष निवारण तत्पराः अयि सुसंस्कृताः दर्शकाः। संस्कृत महात्म्यम् अवलम्ब्य वार्तावल्याः प्रक्रमं सततं निर्बाधं सारयितुकामाः पुनरपि समर्पयामः। सस्वागतं नमो नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। अहमस्मि एष नारायण दत्तमिश्रः। अहं च एषः गवीशद्विवेदी। दर्शकाः, किं किं यः संसारे श्रेयस्करम् इति सर्वदैव चिन्तनपराः दरीदृश्यन्ते ननु मानवाः। सत्यम्। एवं विधा मतिः वस्तुतः भवति समेषां। तावत् श्रेयस्करसरण्यां किमस्ति श्रेष्ठम् इति ज्ञातुं कः न स्यात् समुद्यतः। एवम् अतएव प्रस्तूयमानं सुभाषितं विशदयति अद्य तावत् किमस्ति श्रेष्ठं सर्वतः शान्तिदं च। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम्। अभ्यास से ज्ञान उत्कृष्ट है, जबकि ज्ञान से भी उत्कृष्ट ध्यान कहा गया है। ऐसे ही ध्यान से भी उत्कृष्टता कर्मफल के त्याग की कही गई है और इसी त्याग की भावना द्वारा ही तत्काल शांति प्राप्त हुआ करती है। Knowledge is superior to blind action, meditation to mere knowledge, renunciation of the fruit of action to meditation, and where there is renunciation, peace follows immediately. सम्यक्। शांति सहकृतं श्रेष्ठता महिमानं सर्वे अंगीकुर्युः एव। आम्, सम्प्रति तु क्रमः समागतः एतत् सप्ताहावधौ संगृहीतानां वार्तानां प्रसारणस्य। अवश्यम्। अधुना यथाक्रमम् अविलम्बं प्रस्तुमः प्रवाहपराः प्रवाहिवार्ताः एताः। प्रधानमंत्री नरेंद्र मोदी उडुपी नगर्यां श्रीकृष्णमठे आयोजिते लक्षकण्ठ गीतापारायण समारोहे सहभागं कृतवान्, यत्र विभिन्नेभ्यः क्षेत्रेभ्यः समागताः एकलक्षसंख्याकाः प्रतिभागिनः युगपदेव श्रीमद्भगवद्गीतायाः पाठं कृतवन्तः। प्रधानमंत्री नरेंद्र मोदी उडुपी नगर्यां कृष्णमठमन्दिरे नवनिर्मितस्य सुवर्णतीर्थमण्डपस्य समुद्घाटनं विहितवान्। प्रसिद्धस्य श्रीकृष्णमठस्य स्थापनाम् 800 वर्षपूर्वं वेदान्तस्य द्वैतदर्शनसंस्थापकः श्रीमाधवाचार्यः कृतवान् आसीत्। तत्रैव गोवानगर्यां 77 फीट् परिमितायाः प्रभु श्रीरामस्य विशालकांस्य प्रतिमायाः अनावरणमपि कृतवान् प्रधानमन्त्री मोदी। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या आन्ध्रप्रदेशस्य पुट्टुपर्थी स्थिते प्रशान्तिनिलयम् इत्यत्र आयोजिते श्री सत्यसाई बाबा इत्येतस्य विशिष्टे शताब्दी समारोहे अवदत् यत् श्री सत्यसाई बाबा इत्येतेन अनेक समाजकल्याणकार्याणि विधाय समुत्कृष्टमानवतायाः उत्तमम् उदाहरणं पुरस्कृतम्। मुख्यमंत्री डॉक्टर मोहन यादवः उज्जैन नगर्यां स्थितात् आकाशवाणी केन्द्रात् समग्र प्रसारणम् अथ मालवी इत्येतस्याम् उपभाषायां वार्ता प्रसारणं समारब्धवान्। कार्यक्रमे सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्यसौ अपि उपस्थितः जातः। वाराणस्यां स्वर्वेद मंदिर प्रांगणे आयोजिते 25 कुण्डीय यज्ञे लक्षाधिकाः जनाः सश्रद्धं सहभागं विहितवन्तः। अत्र शरीरेण सह मनसः वातावरणस्य च शुद्धिसम्पूरितेन उद्देश्येन सहकृताः श्रद्धालवः सनातन परम्परायाः साक्षित्वम् अभजन्त। श्रीलङ्कादेशे चक्रवातस्य दितवाः इत्येतस्य दुष्प्रभावकारणेन साम्प्रतं यावत् तत्र प्रायः 56 जनानां मृत्युः अभवत्। 23 जनाः च तत्र विलुप्ताः सूच्यन्ते। तावत् चक्रवातेन प्रायः 44,000 जनाः दुष्प्रभाविताः सन्ति। चक्रवात दुष्प्रभावमालक्ष्य भारतस्य तटवर्ती राज्येषु अपि सुरक्षा सम्बद्धा सञ्चेतना प्रकाशितं गता अस्ति। हांगकांग इत्येतस्य स्थलस्य ताइपो इत्याख्यक्षेत्रे स्थिते वांग फुक कोर्ट इत्यत्र उद्दीप्ते भीषणाग्निकाण्डे मृतकानां संख्या समेध्य प्रायः 150 सञ्जाता। 200-तपि अधिकं जनाः तत्र साम्प्रतमपि विलुप्ताः सूच्यन्ते। अधिकारिणाम् अनुसारं घटनास्थले सहायताकार्यं सम्पन्नतां गतम्। तावत् दुर्घटनायां सम्बद्धाः अनेके अधिकारिणः निगडिताः जाताः।
गोवाराज्ये 56तमस्य अन्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य भव्यः चित्ताकर्षकः च समापनसमारोहः सम्पन्नतां गतः। एतस्मिन् हि भव्यकार्यक्रमे प्रतिष्ठितं स्वर्णमयूरपुरस्कारं समेत्य विभिन्नासु श्रेणीषु पुरस्काराः प्रदत्तं गताः। प्रवाहिन्यः प्रवाहिवार्ताः एताः नूतनतथ्यानां ज्ञापनेन सह भाषादृष्ट्या अधिकावधानार्थं प्रेरयन्ति अस्मान्। यत्र किं किं विशिष्टम् अधिकावधानयोग्यं हि संस्कृतसंसारे इत्यपि यथा समयं ज्ञापयामः वयम्। नूनं दर्शकाः संस्कृतजगति तु अधिकावधानम् अवलम्ब्य अवधानकलायाः महिमा विशिष्य गीयते साहित्यानुरागिभिः। तावद् अद्य अस्मदीया सहयोगिनी निधि तिवारी इत्यसौ एतस्याः एव अवधानकलायाः स्वरूपं सलक्ष्यं प्रस्तौति स्वीये प्रतिवेदनविशेषे एतस्मिन्। बौद्धिक प्रदर्शनयुता, स्मरणशक्ति समन्विता, सर्जनशील विलसिता च भारतीया कला अवधानकला। एषा हि कला प्राचीना, पारंपरिकी, विशिष्टा, प्रदर्शन कौशल संवलिता च अस्ति, या हि विशिष्टां बौद्धिक कुशलतां प्रदर्शयति। पूर्णमनोयोगेन अवधानज्ञः उत वा अवधानी प्रश्नप्रकारैः विक्षुब्धः विक्षोभितः वा भूत्वा स्वकं ध्यानं न विकर्षयति। अवधातव्यमस्ति यत् अस्याम् अवधानकलायां साहित्यिकी आशुरचना भवति, यत्र संगीत, चिकित्सा, गणित, भूगोल, काव्यसदृशाः विविधाः विषयाः भवन्ति सन्निहिताः। वैदिककालादेव आरभ्य आधुनिककालं यावदपि अवधानस्य परम्परा सततं प्रचलति। तावत् अष्टावधानं, शतावधानं, सहस्रावधानम् इत्यादीनि विशिष्टरूपाणि लोके प्रादेशिकैः प्रकारैः समं दरीदृश्यन्ते। अवधानस्यापि वैविध्यानि बहूनि सन्ति। प्रज्ञावधानं, प्रतिभावधानम् एवं धारणावधानम् इति त्रिधा वैविध्यानि प्राधान्येन उपलभ्यन्ते। धारणावधानम् इति द्वितीयं विशिष्टञ्च। तत्र गीतायाः अथवा काव्यसर्गाणां वा पूर्णतः कण्ठस्थीकरणं कृत्वा बालाः तत्र निरूपणं कुर्वन्ति। आनुलोम्येन, प्रातिलोम्येन अथवा सङ्ख्यातः वा अथवा श्लोक अनुक्रमेण वा ते पूर्णतः निरूपयन्ति। तत्र वस्तुतः धारणायाः एव स्थानं, तत्र प्रज्ञायाः अथवा प्रतिभायाः नातीव स्थानम्। इदं धारणावधानम् इत्युच्यते। जगति प्रतिष्ठिता कलेयं भारतीय सांस्कृतिक परम्परायां महत्वपूर्णं स्थानं भजते। विविधैः भेदैः संवलितायाम् अस्यां कलायां निषिधाक्षरी, समस्यापूरणं, दत्तपदी, आशुकाव्य काव्यवाचनम्, अप्रस्तुतप्रसङ्गः इत्यादयः विषयाः समाविष्टाः भवन्ति। तत्र प्रतिभावधानस्य अङ्गानि कानि इति बहूनां जिज्ञासा समन्वितः भवति। तत्र निषिद्धाक्षरी, समस्यापूर्णं, दत्तपदी एवं चित्रकाव्यम् अथवा उद्दिष्टाक्षरी, संख्याबन्धः, अप्रस्तुतप्रसङ्गः, काव्यवाचनम्, आशुकाव्यम् इत्येवम् 8 अङ्गानि भवन्ति। अवधान प्रक्रियायां तावत् नैके जनाः अवधानिने कठिनान् विषयान् काव्यगत समस्याः च प्रस्तुवन्ति। तावत् तासां सर्वासां समस्यानां नियमसम्बद्धानां समस्यानां समाधानम् अवधानी पूर्ण बौद्धिक कौशलेन समं करोति। अवधानकला केवलम् एका बौद्धिककला न, प्रत्युत मानव मनसः उत्कृष्ट क्षमतानां प्रमाणमपि अस्ति। यत्र बहुषु कार्येषु निष्णातः अवधानी आशु काव्यरचना भवतु उत वा अप्रस्तुतप्रसङ्गः समेषां विषयाणां शीघ्रमेव उपस्थापनं करोति। आधुनिककाले अपि एषा परम्परा ससमयम् एकस्मिन्नेव मञ्चे द्रुतसूचनाप्रबन्धनेन सह भवति। भारतीयज्ञानसम्प्रेषणस्य संस्कृतेः च समेधनाय एषा कला निश्चप्रचम् अग्रे इतोपि पुष्पिता पल्लविता भविष्यति इति कामये। निधि तिवारी विहितं वार्तावलीवृत्तं डीडी न्यूज़। संप्रसरेद् हि सततं सर्वत्र च अवधानकला एषा। निश्चप्रचम्
वस्तुतः अष्टावधानं शतावधानं सहस्रावधानादिकं च समग्रतः संस्कृतसाहित्यगतं वैशिष्ट्यमात्रमेव प्रस्तौति इति निःसंशयम्। दर्शकाः एतत् एव अवधानकला सम्पृक्तं संस्कृतसाहित्यगत वैशिष्ट्यं साक्षात् समुपस्थापयितुम् अद्य अस्मत् समक्षं राजते 200 अवधान सरस्वती पीठाधिपतिः पद्मश्रिया समलंकृतः च विद्वान् डॉक्टर एम नागफणिः शर्मा। नमः वार्तावली दर्शकेभ्यः। त्रिज्या प्रभागान्तर्वर्तिनी संवादक्रमे एतस्मिन् अस्माभिः सह संवादार्थम् उपस्थितः अस्ति पद्मश्रिया सभाजितः कश्चन अतिथिविशेषः। तेलुगु संस्कृत भाषयोः प्रसिद्धः कविः, अवधान सरस्वती पीठस्य पीठाधिपतिः, भारतस्य च एकमात्रं बृहद्2सहस्रावधानी च असौ अस्ति ब्रह्मर्षिः डॉक्टर माडुगुल नागफणी शर्मवर्यः। महोदय, सर्वप्रथमम् एतस्मिन् संवादक्रमे हार्दिकं स्वागतं करोमि। नमो नमः। आशीः। ज्ञातुकामाः वयं यत् वस्तुतः अवधानं किं भवति, अथ भारतीयज्ञानपरम्परायाम् एतस्य किं माहात्म्यं भवति। श्रीमहागणाधिपतये नमः। ऐं महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। प्रप्रथमतया आशुश्लोकेन सरस्वतीं सम्प्रार्थ्य समाधानं ददामि। श्रीमन्मङ्गलधारणं श्रितजगद्वाञ्छावलेः पूरणं कल्याणाभरणं कलावितरणप्राणं कुसुम्भारुणं मञ्जीरावरणं महाकविमनःपङ्केरुहप्रेरणं अम्बायाः चरणं व्रजामि शरणं वाग्वैदुषीकारणम्। एवम् अवधानं नाम काचन यौगिकविद्या, योगविद्या इयम्। अष्टाङ्गयोगविषये अवधानविद्या अन्तर्भूता भवति। प्रायशः इयमेव विद्या साहित्ये अष्टावधानं, शतावधानं, सहस्रावधानं एवं रीत्या श्रूयते। 200 विद्वद्वरेण्याः पृच्छकत्वेन ते वर्तन्ते। 200 तत् बृहत् इत्यस्य 200 संख्यायाः अपि अधिकाः 100 विद्वांसः यत्र प्रवर्तन्ते तद् बृहद् 200 एतत् बृहद् 200 संस्कृत आन्ध्र भाषयोः न्यूनाधिकतया 50 दिनेषु मया कृतं। ज्ञातमस्माभिः यत् भवान् यदा 14 वर्षदेशीयः आसीत् तदा प्रथमवारं भवता अवधानं कृतमासीत्। ततः प्रभृति एतावत्पर्यन्तं प्रायः 200 अवधानसत्राणि भवता कृतानि। वस्तुतः कीदृशः अस्ति भवदीयः अनुभवः? उदाहरणतया वच्मि। अहम् एकस्मिन् सदसि एकः विद्वान् एवं पृष्टवान्, एवम् अपृच्छत्, किमिति? तत्र रूप तेरा, मस्ताना, प्यार मेरा, दीवाना एवं दत्तपद अंशः वर्तते। 4 पदानि दत्वा अभीष्टं कमपि अंशं दत्वा अस्मिन् अंशे प्रयोक्तुं शक्याः एतानि पदानि प्रयोज्यानि इति उच्यते केनापि विदुषा। एवं कोऽपि पृष्टवान्। तत् सन्दर्भे रामस्य चरितम् अधिकृत्य, रामं श्रीरामम् अधिकृत्य श्लोकः वक्तव्यः अस्ति। नीलाभ्ररूपते राम, रूपतेरा, नीलाभ्ररूपते राम, समस्तानां शुभङ्कर। मस्ताना इति पदं वर्तते तत्र। नीलाभ्ररूपते राम समस्तानां शुभङ्कर, तत्तथा प्यार में रामे, दीवाना। 4थं पदं
नदीवानंदवर्धन, नदी इव आनंदवर्धन हे श्रीरामचंद्र इति सद्यः पूरितः श्लोकः। एवं तत्र किं भवति, तत्र दत्तपदांशे दत्तपदांशानि चित्रविचित्राणि भवितुमर्हन्ति। श्लोकः अपि तथा चित्रं रम्यं यथा सर्वैरपि अवगन्तुं शक्यते तथा एव भाव्यः अयं श्लोकः। एवम् अतीव रम्यत्वं तत्र अनुभवे भवति सदा। एवं शब्द संरचना क्रमे ज्ञातुकामः नाम भारतीय भाषाः याः सन्ति तत्रापि विशेषरूपेण संस्कृतम् अत्यन्तं समृद्धा इयं भाषा अस्ति। वस्तुतः संस्कृत तेलुगु भाषयोः अथ अन्यासामपि भारतीयभाषाणां कथं स्थितिं भवान् अद्यत्वे अवलोकयति? अद्य कः विशेषः इति चेत् अस्माकं प्रभुत्वाधिनेतारः ये वर्तन्ते ते महान्तः भारतीयविद्यापरम्परायाम् एताद् अवधानादिकादीनि यानि वर्तन्ते, अवधानादिकाः याः कलाः विद्याः वर्तन्ते तासां विषये ते अतीव बद्धश्रद्धाः वर्तन्ते। सर्वभारतीयभाषासु संस्कृतमेव प्राधान्यम् उपभजते। संस्कृतप्राणिन्यः सर्वा अपि भारतीयभाषाः, संस्कृतप्राणवत्यः सर्वा भाषाः अपि, एवं संस्कृतमूलकाः सर्वाः अपि भारतीयभाषाः अद्य उद्ध्रियन्ते, अद्य समाद्रियन्ते। सत्यं, तस्मादेव वस्तुतः राष्ट्रियशिक्षानीतौ भारतीयभाषासु प्रारम्भिकम् अध्ययनं स्यात् इति तथा प्रशासनेन विचारितमस्ति। एवं नूतनविद्याविधानमपि अत्रैव स्वीक्रियते। सत्यम्। एवं एतस्मिन्नेव क्रमे भवान् प्रसिद्धः कविः अस्ति, विविधानि महाकाव्यानि भवान् रचितवान्। वस्तुतः कानि तानि महाकाव्यानि अथवा काः रचनाः तादृशाः, किं च तासां माहात्म्यं? मया संस्कृतान्ध्रभाषयोः न्यूनाधिकतया 40 अधिक रचनाः कृताः द्वयोः भाषयोः। रैते राजु इति आन्ध्रे महाकाव्यमस्ति मम पद्यकाव्यम्। एवं संस्कृते विश्वभारतम् इति 370 आर्टिकल् एतत् अधिकरणस्य निष्कासन अनन्तरं सद्यः तत्र सरस्वती पीठाधिस्वरूपिणी माता एषा आगता मम पुरतः। किं करोषि भवान्? अत्र शारदा काश्मीरेषु सरस्वती इति खलु वाक्यम्। एवं काश्मीरस्थिता या सरस्वती सा समागता मम सविधौ आगत्य किं कुर्वन् भवान् अत्र आस्ते? एवं एतदधिकृत्य सरस्वत्याः शारदायाः कृपा भवितुं शारदा समर्चनं कर्तुं एषा मुखद्वारः भवति। एवं एतदर्थं काव्यं करोतु इति तदा विश्वभारतं मया रचितं। 700 श्लोकाः अत्र विद्यन्ते अस्मिन् महाकाव्ये। महोदय, अस्माकम् एषः वार्तावली इति कार्यक्रमः अनतिचिरमेव 10 वर्षयात्रां प्रपूरितवान्। अथ अस्माकं 500 अङ्काः अपि अनतिचिरमेव पूर्णतां गताः। एतस्मिन् अवसरे प्रधानमन्त्रीवर्यस्य शुभकामनापत्रमपि अस्माभिः प्राप्तम्। एतत् सर्वमपि संयोज्य किमपि आशुकाव्यं करोतु। भवतु अतीव समीचीनम्। अत्र अस्माकं भारतीयानां भाग्यवशात् प्रभुत्वस्य अधिनेतारः मोदी महाभागाः वर्तन्ते। अस्माकं भाग्यवशात् किमर्थमिति चेत् अस्माकं भाषाणां समुद्धर्ता संस्कृतेः समुद्धर्ता। एवमेव मया उच्यते, रामो धर्मधनुर्धारी कृष्णो व्यूहधुरन्धरः। एवं रामकृष्णौ रामो धर्मधनुर्धारी कृष्णो व्यूहधुरन्धरः। धर्मं व्यूहं समं धृत्वा
धर्मं व्यूहं समं धृत्वा मोदी संसेवते प्रजाः। वार्तावली च सा दिव्या दशवर्षा शुभात्मिका। वार्तावली च सा दिव्या दशवर्षा शुभात्मिका। पंचाशत गुणैर्गण्या एवं 50 गुणैर्गण्या सर्वेषां नतिसन्नुता। वार्तावली चिरं जीयात् यथा दीपावली तथा। वार्तावली चिरं जीयात् यथा दीपावली तथा। भारतीय महाभाषा संस्कृतेश्च विवर्धनी। एवं भवतु। मोदी महाभागस्यापि तत्र अभिनंदनम् अधिगतवती एषा चिरं जीयात् वार्तावली। अस्तु महोदय, शोभनं, बहु शोभनम्। अत्यन्तं हर्षान्विताः वयम्, अथ अस्माकं समग्रः अपि गणः एतस्मै ज्ञानप्रदाय संवादाय, विशेषरूपेण अवधानसम्बद्धाय संवादाय भवान् समयं कल्पितवान्। तदर्थं वार्तावलीगणपक्षतः, दूरदर्शनसमाचारपक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि। नमो नमः। अवधानकला परंपरायाः साक्षात् दिग्दर्शकः सिद्धः संवादः एषः। अधुना प्रस्तुतिक्रमे अग्रे संस्कृतसङ्गीतनिर्झर्यां किमस्ति विशिष्टम् इत्येतस्य ज्ञापनस्य अस्ति समयः। एवं वस्तुतः वन्दे मातरम् इत्येतस्य अस्मदीय राष्ट्रगीतस्य अनतिचिरमेव जाता सार्धैकशतवर्षपूर्तिः इति जानीमः एव वयम्। तर्हि एतत् प्रसङ्गे वन्दे मातरम् इत्येतस्य गीतस्य संस्करणं संस्कृतसङ्गीतनिर्झर्यां प्रस्तुमः अधुना। वन्दे मातरम्, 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 सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरं वन्दे। सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरं वन्दे मातरम्। वन्दे मातरं, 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 वन्दे मातरम्। शुभ्र ज्योत्सना पुलकित यामिनीं फुल्लकुसुमित द्रुमदल शोभिनीं। शुभ्र ज्योत्सना पुलकित यामिनीं फुल्लकुसुमित द्रुमदल शोभिनीं। सुहासिनीं सुमधुर भाषिनीं सुखदां वरदां मातरम्। वन्दे मातरं, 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 वन्दे मातरम्। मधुरमेतत् शस्य श्यामलां शुभ्रज्योत्स्नायुतां मातृभूमिं नूनं सश्रद्धं वन्दते एकैकः अपि भारतीयः। मातृभुवं प्रति सततं विनयपूर्णां प्रणतिं विनिवेद्य सर्वान् स्मारयामः यद् वार्तावल्यै भवत्प्रतिक्रियाः ज्ञातुमपि
उत्सुकाः भवामः वयम् इति। दर्शकाः तर्हि यथा तथ्यं भवन्तः स्वप्रतिस्पन्दनादिकं प्रदर्श्यमानेषु एतेषु सङ्केतेषु अवश्यं प्रेषयन्तः प्रेरयन्तु अस्मान्। अधुना तावत् नूतनस्य अङ्कस्य प्रस्तुत्यर्थं भवदीयाम् अनुमतिं वाञ्छामः। अग्रिमे च अङ्के पुनरपि सरणिबद्धं प्रस्तुतिक्रमम् आनेतुं प्रयासरताः भविष्यामः इति सर्वान् ज्ञापयन्तः सम्प्रति विनिवेदयामः अहर्निशं शुभं मङ्गलं च। नमामि कमलाम् अमलाम् अतुलां सुजलां सुफलां मातरं श्यामलां सारलां सुष्मितां भूषितां धरणीं भरणीं मातरं वन्दे